गर्भकेशिनी रोमकूपेषु कोबेरी त्वचां बागेश्वरी तथा रक्तमज्जा वसामान्य स्थितां दांसि पार्वती अन्त्राणि रात्रिश्च पित्तं मुकुटेश्वरीः पद्मावती पद्मकोशी कफे चूडामणि तथा ज्वालामुखी नखाञ्ज्वालामवेद्य सर्वसंस्थितु शुक्रं ब्रह्मणि रक्षेत् छायां रतेश्वरी तथा अहंकार मनोबुद्धि रक्षेन्मे सर्वधारिणी। प्राणपान तथा व्यानमुदान च समानकं वज्रहस्ता च मे रक्षेत् प्राणं त कल्याणशोभन रसि रूपे च गन्धे च शब्दे स्पर्शति योगिनी सत्यं रजस्समस्यैव रक्षेन्मे नारायणी सदा। आयु रक्षतु वाराही धर्म रक्षतु वैष्णवी यश कीर्ति च लक्ष्मी च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चन्द्रिके पुत्रान् रक्षि महालक्ष्मी भार्या रक्षतु वैष्णवी। पन्थानं शुभदा रक्षन् मार्गं क्षेमश्री तथा राजद्वारि महालक्ष्मी विजया सर्वस्थिता सर्वत्र स्थिता तत्सायिनं तु संस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमे।